सप्तसप्ततितमसर्गः अयोध्या प्रवेशः गते रामे प्रशान्तात्मा रामो दाशरथिर्धनुः वरुणाया प्रमेयाय ददौ हस्ते ससायकम् अभिवाद्य ततो रामो वसिष्ठ प्रमुखान् ऋषीन् पितरं विह्वलं दृष्ट्वा प्रोवाच रघुनन्दनः जामदग्न्यो गतो रामः प्रयातु चतुरङ्गिणी अयोध्याभिमुखी सेना त्वया नाथेन पालिता रामस्य वचनं श्रुत्वा राजा दशरथसुतं बाहुभ्यां सम्परिष्वज्य मूर्ध्नि चाघ्राय राघवं गतो राम इति श्रुत्वा हृष्टप्रमुदितो नृपः पुनर्जातं तदा मेने पुत्रमात्मानमेव च चोदयामास तां सेनां जगामाशु ततः पुरीं पताकाध्वजिनीं रम्यां तूर्योद्घुष्टनिनादितां सिक्तराजपथां रम्यां प्रकीर्णकुसुमोत्करां राजप्रवेशसुमुखैः पौरैर्मङ्गलवादिभिः सम्पूर्णां प्राविशद् राजा जनौघैः समलङ्कृतां पौरैः प्रत्युद्गतो दूरं द्विजैश्च पुरवासिभिः पुत्रैरनुगत श्रीमान् श्रीमद्भिश्च महायशाः प्रविवेश गृहं राजा हिमवत्सदृशं प्रियम् ननन्द स्वजनै राजा गृहे कामै सुपूजितः कौसल्या च सुमित्रा च कैकेयी च सुमध्यमा वधू प्रतिगृहे युक्ता याश्चान्या राजयोषितः ततः सीतां महाभागाम् ऊर्मिलां च यशस्विनीं कुशध्वजसुते चोभे जगृहुर्नृपपत्नयः मङ्गलालापनैश्चैव शोभिताक्षौमवाससः देवतायतनान्याशु सर्वास्था प्रत्यपूजयन् अभिवाद्याभिवाद्यांश्च सर्वा राजसुतास्तदा स्वं स्वं गृहमथासाध्य कुबेरभवनोपमम् गोभिर्धनैश्च धान्यैश्च तर्पयित्वा द्विजोत्तमान् रेमिरे मुदिता सर्वाः भर्तृभिः सहिता रघः कुमाराश्च महात्मानो वीर्येणा प्रतिमा भुवि कृतधारा कृतास्त्राश्च सधना ससुहृज्जनाः शुश्रूषमाणा पितरं वर्तयन्ति नरर्षभाः काले काले तु नीतिज्ञाः तोषयन्तो गुरुं गुणैः कस्यचित्त्वत कालस्य राजा दशरथसुतम् भरतं कैकेयी पुत्रम् अब्रवीद् रघुनन्दनः अयं केकयराजस्य पुत्रो वसति पुत्रकः त्वां नेतुमागतो वीर युधाजिन्मातुलस्तव श्रुत्वा दशरथस्यैतत् भरत कैकयी सुतः गमनायाभिचक्रामः शत्रुघ्नसहितस्तदा आपृच्छ्य पितरं शूरो रामं चाक्लिष्टकारिणम् मातृश्चापि नरश्रेष्ठः शत्रुघ्नसहितो ययौ युधाजित् प्राप्य भरतं सशत्रुघ्नं प्रहर्षितः स्वपुरं प्राविशद्वीरः पिता तस्य तु तोषः गते च भरते रामो लक्ष्मणश्च महाबलः पितरं देवसङ्काशं पूजयामास तुस्तदा पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः चकार रामो धर्मात्मा प्रियाणि च हितानि च
मातृभ्यो मातृकार्याणि कृत्वा परमयन्त्रितः गुरूणां गुरुकार्याणि काले कालेन्ववैक्षतः एवं दशरथ प्रीतो ब्राह्मणानैगमास्तदा रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषामदीयशालोके रामसत्यपराक्रमः स्वयंभूरिव भूतानां बभूव गुणवत्तरः रामस्तु सीतया सार्धं विजहार बहून् ऋतून् मनस्वी तद्गतमनाः नित्यं हृदि समर्पितः प्रिया तु सीता रामस्य दारा पितृकृता इति गुणाद्रूपगुणाच्चापि प्रीतिर्भूयोऽभ्यवर्धत तस्याश्च भर्ता द्विगुणं हृदये परिवर्तते अन्तर्गतमभिव्यक्तम् आख्यातिहृदयं हृदा तस्य भूयो विशेषेण मैथिलीजनकात्मजा देवताभिः समारूपे सीता श्रीरिव रूपिणी तया स राजर्षिसुतोऽभिरामया समेयिवानुत्तमराजकन्यया अतीव रामशुशुभेति कामया विभुश्रिया विष्णुरिवामरेश्वरः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे अयोध्याप्रवेशो नाम सप्तसप्ततितमः सर्गः।